येनाक्षरक्षमाम्नाय अधिगम्यं महेश्वरात् कुरुस्तं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं मुनित्रयं नमस्कृत्य तदुक्ते परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। वयम् इदानीं कियत्पर्यन्तम् आगतवन्तः? अद्य तु अहं सम्भाजीनगरतः भवता सह अस्मि अद्य। सूत्रसङ्ख्या कियदस्ति? 1920 अभवत्। एवम् 1921 इतोपि करणीयम् अस्तु। एकनिमेषः। वन् ओ बहु पृष्ठतः अस्मि। ओ रैट् व्रीह्यादिभ्यश्च अधिनिठनौ रैट् इतः करणीयं न। दन्तशिखासंज्ञायाम् इति वयं ह्यः पठितवन्तः। दन्तावलोहस्ति शिखावलः केकी इति रूपद्वयं वयं ह्यः पठितवन्तः। तत्र अद्य अग्रिमं सूत्रं ज्योत्स्ना सप्तमिश्रा शृङ्गिणोर् शृङ्गिणोर्जस्विन् शृङ्गिण ऊर्जस्विन् ऊर्ज के शब्दाः सन्ति ज्योत्स्ना तमिश्रा शृङ्गिण ऊर्जस्विन् ऊर्जस्वल गोमिन् तदनन्तरं पुनः मलिनमलीमसाः इति सूत्रम्। सूत्रमेकवारं पश्यतु। ज्योत्स्ना तमिश्रा शृङ्गिण ऊर्जस्विन् ऊर्जस्वल गोमिन् मलिनमलीमसाः गोमिन् मलिनमलीमसाः इति आहत्य अष्टशब्दाः निपात्यन्ते अत्र। अष्टशब्दाः अत्र निपात्यन्ते, मत्वर्थे निपात्यन्ते एते शब्दाः। ज्योत्स्ना तमिश्रा पुनः शृङ्गिणा ऊर्जस्विन् ऊर्जस्वल मलिन अनन्तरं मलीमस एते शब्दाः निपात्यन्ते, मत्वर्थे निपात्यन्ते इति उक्तं। मत्वर्थे एते शब्दाः निपात्यन्ते। ज्योतिषः उपधालोपः नश्च प्रत्ययः एते वस्तुतः प्रक्रिया अत्र महत्वपूर्णा नास्ति, कारणं सर्वे शब्दाः निपातिताः शब्दाः इति कृत्वा तत्र वस्तुतः अस्माकं प्रक्रियादृष्ट्या एतस्य आवश्यकता नास्ति। ज्योतिषः उपधालोपः, ज्योतिषः इति शब्दस्य तत्र उपधायाः इकारस्य लोपः भवति इति एकमस्ति। तर्हि ज्योतिष इति ज्योक्ष इति भवति, तस्य इकारः गच्छति चेत् इकारस्य लोपः यदि भवति चेत् षकारः सकारः भवति, तर्हि ज्योतिष इति भवति, ज्योत्स इति भवति। ज्योतिष इति शब्दः षकारात् पूर्वस्य इकारस्य तत्र लोपः उपधालोपः, उपधालोपः इति षकारात् पूर्वतन इकारस्य लोपः। इकारस्य लोपः भवति चेत् इणः इति इण् इति इण् इकारः निमित्तम् आदेश अर्थात् सकारस्य षकारादेशे इकारः निमित्तम् अस्ति, तन्निमित्तं गच्छति चेत् स्वाभाविकं तत्र षकारः सकारः भवति, तर्हि ज्योत्स इति भवति, ज्योत्स इति भवति, ज्योत्स इति भवति, ज्योत्स इति भवति। पुनः तत्र तेन सह एक नश्च प्रत्ययः अपि भवति, नकारः कश्चन प्रत्ययः अपि भवति। सर्वं निपातितं रूपं, प्रक्रिया नास्ति, तेन कारणेन तर्हि ज्योत्स न ज्योत्स्ना इति अचाद्यदष्टाप् टाप् टाप् प्रत्यये प्रथम एकवचने ज्योत्स्ना इति रूपं भवति। ज्योत्स्ना इति चन्द्रिका इत्यर्थः। ज्योत्स्ना इत्यस्य ज्योत्स्ना ज्योत्स्नावयवात् ज्योतींषि तानि अस्यां सन्ति इति विग्रहे ज्योतिष् शब्दात् न स्यात् इत्यर्थः।
तत्र तत्र किमस्ति तस्य विग्रहवाक्यं तु किमस्ति ज्योतींषि ज्योतींषि अस्यां सन्ति ज्योतींषि अस्यां सन्ति इत्यर्थे ज्योतींषि अस्यां सन्ति इत्युक्ते अर्थात् प्रकाशयुक्ता चांदनी वाली तत्र एवमस्ति ज्योत्स्ना इति शब्दः ज्योत्स्ना इति चंद्रिका ज्योत्स्ना इति चंद्रिका इति प्रसिद्धार्थः ज्योत्स्ना चंद्रिका इति प्रसिद्धार्थः अनन्तरं पुनः तर्हि ज्योत्स्ना इति शब्दः निष्पादितः तत्र अव्युत्पन्नः शब्दः निपातितः शब्दः राइट द्वितीयः शब्दः अस्ति तमिश्र इति शब्दः तमिश्र तमिश्र इति शब्दस्य तमः अस्य अस्ति इति तमः अस्य अस्ति इति तमिश्र इति शब्दः तमिश्र इति शब्दस्य तमः अस्य अस्ति इति तमिश्र रात्रि इत्यर्थः तमिश्र रात्रि यदा अत्यन्त अन्धकारयुक्ता रात्रि इति तमिश्र इति अंधकार सामान्यतः चंद्रिका भवति तदपेक्षा यदा यदा अमावास्या इत्यादि भवति तस्य दिनस्य रात्रि तत् अमिश्र इति भवति तत्र तमस इति शब्दः तमस इति शब्दात् रक् इति प्रत्ययः निपातितः तमिस तमस इति शब्दात् रक् इति प्रत्ययः तमिश्रक् ककारस्य लोपः तमिश्र तमिश्र इति शब्दः भवति तमस इति भवति तमस तदनन्तरं पुनः अकारस्य इकारादेशः भवति तमिस इति भवति अहं पुनरपि वदामि एतत् सर्वं महत्वपूर्णं नास्ति निपातितशब्दाः तदेव तथापि आचार्यः तत्र कौन्दीकारः कथयति तमसः उपधायाः इत्वं रश्च तमसः उपधायाः रत्वं एतत् तमसः उपधायाः रत्वम् इत्वं रश्च इति तमस इति शब्दः उपधा अकारः उपधायाः अकारस्य स्थाने इकारादेशः तर्हि तमस इति तमिस तमिस इति भवति सकारस्य लोपः सकारोत्तराकारस्य लोपः यस्येति च इति तदनन्तरं रश्च र इति आदेशः र इति प्रत्ययः र इति प्रत्ययः तर्हि तम तमिस इति भवति तमिस इति भवति तमिस तमिस इति शब्दात् र भवति तर्हि तमिश्र इति शब्दः भवति तमिश्र तमिश्र इति शब्दः भवति ततः पुनः अचाद्यतष्टाप् इति टाप् प्रत्ययः स्त्रीत्वमतन्त्रम् इति तत्र स्त्रीत्वमतन्त्रम् एवं सूत्रे उक्तं नास्ति तस्य स्त्रीत्वविवक्षा एव अस्ति इति करणीयम् इति तथा नास्ति नियमः स्त्रीलिङ्गे एव एतस्य प्रयोगः भवति इति तथा नियमः नास्ति अर्थात् एवम् एवं शास्त्रे तथा प्रतिपादितं नास्ति तदेव उक्तं स्त्रीत्वम् अतन्त्रं तमिश्रम् इत्यपि तेन कारणेन रूपमस्ति नपुंसकलिङ्गे अपि रूपं भवति तमिश्र इति स्त्रीलिङ्गे अपि रूपमस्ति तमिश्रम् इति नपुंसकलिङ्गे अपि रूपमस्ति इति तत्र उभयमपि आचार्यः सूचितवान् तमिश्र तदनन्तरं स्त्रीत्वमतन्त्रं तमिश्रम् इति रैट् अग्रे शृङ्गादिनच् इति अग्रिमं शृङ्गशब्दः शृङ्गशब्दात् इनच् इति प्रत्ययः निपात्यते शृङ्गशब्दात् निपात्यते इनच् शृङ्गिणः शृङ्गम् अस्य अस्ति इति शृङ्गी शृङ्गम् अस्य अस्ति इति शृङ्गम् अस्य अस्ति इति शृङ्गिणः इति शब्दः शृङ्गिणः इति शब्दः भवति शृङ्गशब्दः शृङ्गिणः इति शृङ्गिणः इति कोऽपि भवति शृङ्गिणः इति हरिणः हरिणः शृङ्गिणः अस्ति हरिणः तादृश यस्य यस्य जन्तोः शृङ्गः अस्ति सः हरिणादयः हरिणादयः भवति रैट् तर्हि शृङ्गशब्दात् इनच् प्रत्ययः शृङ्गशब्दात् इनच् प्रत्ययः भवति शृङ्गादिनच् इति उक्तं शृङ्गादिनच् शृङ्गशब्दः शृङ्गशब्दात् इनच् प्रत्ययः भवति चेत् इन इति अवशिष्यते शृङ्ग इन यस्येति च इति अकारलोपः शृङ्ग इन शृङ्गिन शृङ्गिन नकारस्य नकारादेशः तर्हि शृङ्गिण इति शब्दः निष्पद्यते शृङ्गिणः इति अकारान्तशब्दः शृङ्गिणः एवं तदनन्तरं पुनः किमस्ति ऊर्जस्
ऊर्जस्वलः इति शब्दः ऊर्जस्वलः ऊर्जस्विन् ऊर्जस्वलः इति तत्र द्वयम् अस्ति तत्र ऊर्जसः वलच् इति अस्ति ऊर्जसः वलच् तत्र एकं तु ऊर्जस्वी इति प्रथमः शब्दः तदनन्तरं पुनः ऊर्जस्वी इति विन् विन् प्रत्ययान्तः शब्दः विनिरपि इति उक्तम् ऊर्जस् ऊर्जसः वलच् भवति चेत् ऊर्जस्वलः इति रूपं भवति तेन बाधा मा बूधिति विनिरपि विनिप्रत्ययः अपि अस्ति विनिप्रत्ययः अपि अस्ति ऊर्जः अस्य अस्ति ऊर्जः अस्य अस्ति इत्यर्थे ऊर्जशब्दात् विन् विनिप्रत्ययः विनि विनिप्रत्यय अन्तिम इकारः तु इत्संज्ञकः लोपः विन् इति अवशिष्यते विन् ऊर्जस् प्लस् विन् ऊर्जस्विन् इति प्रातिपदिकम् ऊर्जस्विन् इति प्रातिपदिकं भवति ऊर्जस्विन् ऊर्जस्विन् इति प्रातिपदिकस्य प्रथम एकवचने भवन्तः जानन्ति ऊर्जस्वी इति प्रथम एकवचनं ऊर्जस्वी ऊर्जस्विनौ ऊर्जस्विनः इति सिद्धरूपं भवति तर्हि वलच्छिति तेन बाधा न भवेत् वलच्छिति प्रत्ययेन विन् इत्यस्य बाधा न भवतु इति कृत्वा उभयमपि अस्ति उभयनिर्देशः अर्थात् वलच् प्रत्ययः अपि भवति ऊर्जशब्दात् विनिप्रत्ययः अपि भवति रूपद्वयं तत्र निपात्यते एकम् अस्ति ऊर्जस्वी इति शब्दः अपरः शब्दः अस्ति ऊर्जस्वलः उभयमपि ऊर्जः अस्ति शक्तिमान् शक्तिमान् इत्यर्थे शक्तिशाली इत्यर्थे ऊर्जस्वी इत्यपि रूपमस्ति ऊर्जस्वलः इत्यपि रूपमस्ति ऊर्जस्वी इति नकारान्तशब्दः ऊर्जस्वी ऊर्जस्विन ऊर्जस्विनः इति नकारान्तशब्दः वलच् प्रत्ययः भवति चेत् किमपि नास्ति तत्र स्पष्टम् ऊर्जस् ऊर्जशब्दात् वलच् वलच् प्रत्ययस्य चकारस्य संज्ञालोपः ऊर्जस्वल ऊर्जस्वल इति भवति चेत् ऊर्जस्वल इति रूपं भवति ऊर्जस्वलः इति अकारान्तशब्दः ऊर्जस्वलः ऊर्जस्वलौ ऊर्जस्वलाः इति अकारान्तशब्दः भवति ऊर्जः असुगागमः इति वृत्तिस्तु चिन्त्या ऊर्जशब्दात् कुत्रचित् असुक् इति आगमः असुक् असुक् इति कश्चन आगमः अस्ति इति कुत्रचित् वृत्तिकारः हरदत्तः वृत्तिग्रन्थे हरदत्तस्य मतमस्ति तद् वस्तुतः चिन्त्यम् इति तद् तथा न दृश्यते इति मनोरमाकारः किं वदति इति पश्यामः ऊर्जस्वती इत्यत्र वलभावेन तत्सन्नियोगशिष्टस्य असुखागमस्य अप्रसक्तः तत्र ऊर्जस् इति अव्युत्पन्नं प्रातिपदिकम् अवश्यम् अभ्युपेयम् इति पश्यतु अस्मिन् विषये अहम् अधिकं न वदामि परन्तु एकमस्ति असुखागमः इति वृत्तिः अस्ति हरदत्तः वृत्तिग्रन्थे ऊर्जशब्दात् असुक् इति कश्चन आगमः ऊर्जस्वतीः इतिवत् असुन्नन्दत्वेनैव उपपत्तेः तत्र एवमस्ति असुखागमः इति कश्चन अस्ति इति वृत्तिकारः वदति परन्तु सः आगमः तेन ऊर्जस् असुखागमान्तशब्दः ऊर्जस् इति परन्तु तथा नास्ति सा वृत्तिः तु चिन्त्या सा वृत्तिः तु एतेन भट्टोजिदीक्षितेन अङ्गीकृता नास्ति तेन कारणेन तद् वस्तुतः इदानीम् अत्र अस्माभिः न चिन्तनीयम् इति तस्मिन् विषये तत्र विवरणं तावदेव अस्ति अग्रे किमस्ति ऊर्जस् इति अस्तु तत्र पश्यतु वलच् न भवति चेत् ऊर्जस्वतीः इति रूपं भवति ऊर्जस्वतीः इतिवत् असुक् अन्तत्वेन एव उपपत्तेः इति असुकागमस्य आवश्यकता नास्ति इति सारांशः गोशब्दात् मिनिः गोमी इति शब्दः गोशब्दात् गौः अस्य अस्ति गौः अस्य अस्ति इति गोमी इति शब्दः गौः अस्य अस्ति इति गोमी गोमी इति शब्दः गोमी कथं भवति गोमी इति शब्दः मिनि प्रत्ययः गोशब्दात् मिनि प्रत्ययः तर्हि इकारः इत् मिन् गोमिन् गोमिन् इति
प्रातिपदिकं गो प्लस मिनी मिनी इत्यस्य इकारस्य संज्ञालोपः गोमिन् गोमिन् इति प्रातिपदिकं गोमिन् इति नकारान्त प्रातिपदिकं भवति चेत् ततः प्रथम एकवचने गोमी इति शब्दः उत्पन्नः भवति गोमी इति शब्दः प्रथम एकवचनं गोमी गोमी इति शब्दः भवति तर्हि अग्रिमः शब्दः अस्ति मलशब्दः मलशब्दात् इनच् इनच् प्रत्ययः भवति चेत् मलिनः इति शब्दः मलिनः मलिनः इति शब्दस्य व्युत्पत्ति कथं भवति मलिनशब्दस्य मलशब्दः मलशब्दः अस्ति तत्र मैला इत्यर्थे मलशब्दः मलशब्दात् कः प्रत्ययः भवति इनच् इनच् प्रत्ययः भवति इनच् प्रत्ययः भवति चेत् चकारस्य तत्र लोपः भवति इन इति अवशिष्यते इन इति अवशिष्यते मल इन यस्य इति चेत् मलशब्द लकारोत्तर अकारस्य लोपः लकारोत्तर अकारस्य लोपः भवति चेत् मल इन मलिन मल इन मलिन इति भवति मलिनशब्दः अकारान्तः मलिनः मलिनो मलिनः ईमसत् इति एकः प्रत्ययः ईमसत् ईमसत् इति तद्धित प्रत्ययः निपातितः प्रत्ययः ईमसत् इति शब्दात् मलशब्दादेव मलीमसः इति शब्दः मलीमसः मलीमसः इति शब्दस्य व्युत्पत्ति मलशब्दात् ईमसच् इति प्रत्ययः मलशब्दात् कः प्रत्ययः ईमसत् मलम् अस्य अस्ति इति मलम् अस्य अस्ति इति मलशब्दात् ईमसत् इति प्रत्ययः तर्हि तत्र ईमस इति अवशिष्यते ईमस मल ईमस यस्य इति चेत् अकारलोपः मल ईमस मलीमस मलीमसः इति शब्दः भवति यदि अकारान्त मलीमसः इति अकारान्तशब्दः एते सर्वे शब्दाः बहु प्रसिद्धाः शब्दाः केवलम् अत्र नवीनशब्दाः नाम गोमी इति शब्दः किञ्चित् नवीनशब्दः दृश्यते अन्य ज्योत्स्ना तमिश्रं शृङ्गिणः ऊर्जस्वल ऊर्जस्वी ऊर्जस्वलः अनन्तरं मलिनः मलीमसः एते सर्वे शब्दाः चिरपरिचितशब्दाः तत्र नावीन्यं किमपि नास्ति केवलं तस्य निष्पत्ति अस्माभिः दृष्टम् अत इनिठनौ इति अग्रिमं सूत्रं द्विपदं सूत्रम् अत इनिठनौ इति अत इनिठनौ इति तदस्य अस्ति अस्मिन् इति अनुवर्तते तदस्य अस्ति अस्मिन् इति तत्र अनुवर्तते तत्र तद्धिताः ज्ञाप्रातिपदिकात् इत्यादि पूर्वोक्तप्रकारेण सर्वे अधिकाराः अत्रापि भवन्ति पश्यतु अदन्तात् अदन्तात् मत्वर्थे इनि ठन् एतौ स्तः इति सूत्रार्थः तत्र किमस्ति अदन्तात् अकारान्तशब्दात् अकारान्तात् प्रातिपदिकात् अकारान्तात् प्रातिपदिकात् मत्वर्थेः मत्वर्थे के के कौ प्रत्ययौ इनि इति प्रत्ययः अनन्तरं ठन् इति प्रत्ययः इनि इति प्रत्ययः ठन् इति प्रत्ययः एवं प्रत्ययद्वयं तत्र विधीयते एतौ प्रत्ययौ स्तः इत्यर्थः अदन्तात् मत्वर्थे इनि ठन् इति प्रत्ययौ द्वौ प्रत्ययौ स्तः समुच्चयार्थक अन्यतरस्य अन्यतरस्यां ग्रहणानुवृत्तेः मतुपि भवति तत्र पश्यतु अत इनि ठनौ इति तत्र समुच्चयार्थक अन्यतरस्याम् इति शब्दस्य ग्रहणमस्ति सः वदति आचार्यः बालमनोरमाकारः वदति तत्र अन्यतरस्यां शब्दस्यापि ग्रहणं कर्तव्यम् इति परन्तु मनोरमाकार सिद्धान्तकौमुदीकारः तथा किमपि न प्रतिपादितवान् अस्ति बालमनोरमाकारः वदति समुच्चयार्थक अन्यतरस्यां ग्रहणानुवृत्तेः अर्थात् अन्यतरस्याम् इत्यपि तत्र अनुवृत्ति करणीया अस्ति अनुवृत्ति करणीया अस्ति इति कृत्वा कः लाभः इत्युक्ते अकारान्तशब्देभ्यः प्रातिपदिकेभ्यः मत्वर्थे इनि प्रत्ययः अपि भवति ठन् प्रत्ययः अपि भवति तेन सह मत् प्रत्ययः अपि भवति इति तस्य कथनस्य आशयः अर्थात् प्रत्ययत्रयं भवति इनि इति भवति ठन् इति प्रत्ययः भवति तेन सह तत्र किं मतु प्रत्ययः अपि भवति इति तस्य आशयः तर्हि तेन तेन रूपत्रयं भवति रूपत्रयं भवति तत्र इति कस्य मतमस्ति मनोरमाकारस्य मतमस्ति
परंतु सिद्धान्तकौमुदीकारः तथा सः न प्रतिपादितवान् अस्ति। तेन कारणेन दण्ड सिद्धान्तकौमुद्यां पश्यतु रूपद्वयमेव दत्तमस्ति, दण्डी अनन्तरं दण्डकः दण्डिकः इति रूपद्वयमस्ति, परन्तु दण्डवान् इत्यपि रूपमस्ति इति मनोरमाकारः, बालमनोरमाकारस्य मते दण्डवान् इत्यपि शब्दः अस्ति। एनिवे अस्तु नाम का चिन्ता, दण्डी इति शब्दः अकारान्तः शब्दः, दण्डशब्दः, दण्डः अस्य अस्ति इति दण्डी, दण्डः अस्य अस्ति इति दण्डी, दण्डः अस्य अस्ति इति दण्डी, दण्डशब्दात् दण्डशब्दात् इन्, दण्डशब्दात् इन्, दण्ड इन् इति चेति अकारलोपः, तर्हि दण्ड इन् दण्डिन्, दण्डिन् इति नकारान्तशब्दः, दण्डिन् इति नकारान्तशब्दः, प्रथमा एकवचने दण्डी, दण्डी दण्डिनौ दण्डिनः, दण्डी दण्डिनौ दण्डिनः इति सुधरुः इति इकार नकारान्तशब्दः। अनन्तरं यदि ठन् प्रत्ययः भवति चेत् दण्डशब्दात् ठन् प्रत्ययः, ठन् प्रत्ययः भवति चेत् नकारस्य लोपः ठ ठस्य इकः इति इकादेशः, ठस्य इकः दण्ड इक यस्य इति चेत् अकारलोपः, दण्डिक दण्डिकः इति शब्दः, दण्डः अस्य अस्ति इति दण्डी अपि अस्ति दण्डकः अपि अस्ति। देन् तदनन्तरं किं भवति, यदि मतुप् प्रत्ययः भवति चेत् मतुप् प्रत्ययपक्षः अत्र तु मन सिद्धान्तकौमुद्यां तु न दत्तमस्ति, मनोरमायाम् अस्ति, तर्हि दण्डशब्दात् मतुप् प्रत्ययः भवति चेत् दण्ड मत्, दण्डमत् इति भवति, माधुपदायार् मधुर्वायवादिभ्यः इति सूत्रेण तत्र मकारस्य वकारादेशः भवति। तर्हि भवन्तः जानन्ति तद्वयं पठितवन्तः अकारान्तशब्दः, तत्र दण्ड दण्डशब्दात् दण्डमत् दण्डवत् भवति, दण्डवत् भवति, दण्डवत् इत्यस्य पुनः वयं जानीमः उपधः दीर्घः नुमागमः इत्यादिकं भूत्वा प्रथमा एकवचने दण्डवान् इति रूपं भवति, दण्डवान् इति नुमागमः उपधः दीर्घः संयोगान्तस्य लोपः दण्डवान् इति रूपं भवति। तत्पूर्वम् अस्माभिः कृतम् इति अहं विवरणं न करिष्यामि, अग्रे गच्छामि। अत इनिठनौ इति सूत्रमत्र समाप्तम्। व्रीह्यादिभ्यश्च इति अग्रिमं सूत्रं, व्रीह्यादिगणः गणपठितशब्देभ्यः व्रीह्यादिगणे के शब्दाः भवन्ति, व्रीहि माया शाला शिखा माला मेखला केका अष्टका पताका चर्मन् वर्मन् दंष्ट्रा सप्ञा वडवा कुमारी नौ वीणा बलागा यवघतनौ कुमारी इति एते सर्वे शब्दाः व्रीह्यादिगणपठितशब्दाः, एतेभ्यः गणपठितशब्देभ्यः व्रीह्यादिभ्यश्च इति एतेभ्यः पूर्वसूत्रादि इनिठनौ इति अनुवर्तते, इनिठनौ इति अत्र अनुवर्तते, इनिठनौ इति द्वयोः अनुवृत्तिः अस्ति, तदस्य अस्ति अस्मिन् इति अनुवृत्तिः अस्ति, अन्य सर्वज्ञा प्रातिपदिकाद इत्यादि अधिकाराः यथापूर्वं भवति। तर्हि व्रीह्यादिगणः व्रीह्यादिगणपठितशब्देभ्यः व्रीह्यादिगणपठितशब्देभ्यः किं भवति, मत्वर्थे इनिठनौ स्तः, इनि अनन्तरं ठन् इति प्रत्ययद्वयं भवति, इनिठनौ स्तः रैट्। तत्र वस्तुतः एवमस्ति आचार्यस्य मतमस्ति, न च सर्वेभ्यः व्रीह्यादिभ्यः इनिठनौ एव इनिठनौ इष्यते इति, तत्र सर्वव्रीह्यादिगणपठितेभ्यः सर्वेभ्यः शब्देभ्यः इनि प्रत्ययः अनन्तरं ठन् प्रत्ययः च न भविष्यतः इति आचार्यस्य मतं। किं तर्हि, तर्हि कथं भवति, कुत्र किं भवति, कस्मात् कः शब्दः भवति इति चेत्, शिखामाला सप्न्यादिभ्यः इनिः यव कलादिभ्यः इकः इति आचार्यः किञ्चित् भिन्नं तत्र आचार्यः वदति, तत्र इनि प्रत्ययः शिखा माला सप्न्या इत्यादि शब्देभ्यः इनि इनि प्रत्ययः भवति, इन् प्रत्ययः भवति, अनन्तरं यव कलादिभ्यः इक इक इत्युक्ते ठन् इक इति ठन् वार्तिकं तत्र भवति, एतद् वार्तिककारः एवं वार्तिककारस्य मतमस्ति, शिखामाला सप्न्यादिभ्यः इनि यव कलादिभ्यः इकः इति, तत्र गणपाठे गणपाठात् किञ्चित् किञ्चित् पृथक् कृतं, तत्र सर्वेभ्यः शब्देभ्यः व्रीह्यादिगणपठितेभ्यः सर्वेभ्यः शब्देभ्यः इन् प्रत्ययः अपि च ठन् प्रत्ययः इति तथा नास्ति, शिखामाला सप्न्या इति शब्दात् इन् प्रत्ययः भवतु,
यव कलादिशब्देभ्यः अन्य अन्य शब्देभ्यः इक इति भवतु इति वार्तिककारस्य मतम्। तेन केषाञ्चन मतमस्ति यत् सर्वेषां एतेषां शब्दानाम् एवं नियमः, अन्ये ये शब्दाः सन्ति तेभ्यः उभयम् अर्थात् ये अर्थात् शिखा माला संज्ञा इति विहाय यव कला इति विहाय अन्ये ये शब्दाः भवन्ति तेभ्यः इन् प्रत्ययः अपि भवति छन् प्रत्ययः अपि भवति इति तत्र एवम् एकम् एकः विचारः तदा तदा सिद्धान्तकौमुदीविकारस्य मतमस्ति। रैट्, केवलं ज्ञातव्यं तावदेव। तत्र एकम् उदाहरणं तत्र दत्तमस्ति, व्रीहि व्रीहिकः इति रूपद्वयं तत्र दत्तमस्ति। व्रीहि इति व्रीहि इति तत्र व्रीहिशब्दः, व्रीहयः व्रीहयः अस्य सन्ति, व्रीहयः अस्य सन्ति इति विग्रहवाक्ये व्रीहयः अस्य सन्ति, यत्र धान्यादिकमस्ति इत्यर्थे, यदा धान्वाला इत्यर्थे व्रीहि इति शब्दः। व्रीहिशब्दात् इन् इति प्रत्ययः, व्रीहिशब्दात् इन् प्रत्ययः, यस्य इति च इति इकारलोपः, व्रीह इन् व्रीहिन् इति रूपं भवति व्रीहिन्, व्रीहिन् इति रूपं भवति, तस्मात् प्रथमा एकवचने व्रीहि इति, व्रीहि इति शब्दः। एवं ठन् प्रत्ययः भवति चेत् व्रीहिकः, ठस्य इकादेशः व्रीहिकः इति। अग्रिमं सूत्रं तुन्तादिगणः, तुन्तादिभ्यः इलच्, तुन्तादिभ्यः इलच् इति अग्रिमं सूत्रम्। तुन्तादिगणः अस्ति, गणपाठं पश्यतु, गणपाठे अस्ति तुन्तादिगणे तुन्द उदर पिचण्ड यव व्रीहि इति शब्दाः भवन्ति तुन्दादिगणपठितशब्दाः। एतेभ्यः शब्देभ्यः मत्वर्थे इलच् प्रत्ययः भवति, इलच् इलच्च इलच्च इत्युक्ते चकारग्रहणेन इनि प्रत्ययः अपि भवति, ठन् प्रत्ययः अपि भवति, मधु प्रत्ययः अपि भवति, इत्युक्ते आहत्य चत्वारि रूपाणि भवन्ति। इलच् इति प्रत्ययः भवति, इन् प्रत्ययान्तशब्दः अपि भवति, ठन् प्रत्ययान्तशब्दः अपि भवति, मधु प्रत्ययान्तः शब्दः अपि भवति। तर्हि एकैकस्य तुन्दिलः, तुन्दी, तुन्दिकः, तुन्दवान् इति चत्वारि रूपाणि भवन्ति। तुन्दो नाम उदरम्, उदरः बृहदाकारः उदरः, यस्य यस्य उदरम् अधिकमस्ति सः तुन्दिलः। चादिनि, चादिनि चकारात् इनि ठनौ मधुक् च। तर्हि तुन्दशब्दः, तुन्दशब्दात् प्रथमम् इलच् प्रत्ययः, इलच् प्रत्ययः भवति चेत् तुन्द इलच्, यस्येति च इति अकारलोपः, तुन्द इल तुन्दिल इति शब्दः भवति अकारान्तशब्दः। तदनन्तरं पुनः यदि इन् प्रत्ययान्तः, इन् प्रत्ययान्तः भवति तुन्दी इति भवति, तुन्दी, तुन्दी इति शब्दः भवति। तर्हि तुन्दिन् इति शब्दः इन् प्रत्ययान्तः, तुन्दशब्दात् इन् तुन्दिन् इति शब्दः, तुन्दिन् इति भवति चेत् तुन्दी इति इकारान्त तत्र पुल्लिङ्गशब्दः, नकारान्तपुल्लिङ्गशब्दः, तुन्दी, तुन्दिनौ, तुन्दिनः। ठन् प्रत्ययः भवति चेत् तुन्दिकः, ठस्य इकादेशः, ठस्य इकादेशः भवति चेत् तत्र ठस्य इकादेशः भवति चेत् किं भवति, तुन्दिक, तुन्द इक, तुन्दिक। मतुप् प्रत्ययः भवति चेत् तुन्दवान् इति, तुन्दवान् इति। एवं चत्वारि रूपाणि भवन्ति तत्र एतस्य, चत्वारि रूपाणि भवन्ति तत्र। तदनन्तरं पुनः तत्रैव गणसूत्रमस्ति स्वाङ्गादिवृद्धौ इति, विवृद्धि उपाधिकात् स्वाङ्गवाचिनः इलचादयः स्युः इति। विवृद्धौ कर्णौ यस्य, सः कर्णिलः, कर्णी, कर्णिकः। विवृद्धि उपाधिकात् स्वाङ्गवाचिनः इलजादयः भवन्ति, तत्र उदर पिचण्ड यव व्रीहि इत्यादि
शब्दाः भवन्ति तत्र एतेभ्यः शब्देभ्यः यदा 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 विवृद्धि उपाधिका यस्य कस्यापि अवयवस्य यदि वृद्धिः अधिका अस्ति यदि कस्य उदाहरणं कस्यचित् कर्णौ सामान्य अपेक्षया इतोपि अधिकम् अस्ति यदा गणेशस्य कर्णौ इव गणेशस्य कर्णौ इव भवतः तर्हि किं भवति तस्य कर्णयोः किमस्ति विवृद्धिः अस्ति अर्थात् यदा परिमाणमात्र अपेक्षया अधिकमस्ति अधिकमस्ति इति विवृद्धिः इति तत्र तस्मिन् अर्थे यत्र विवृद्धौ कर्णौ विवृद्धौ कर्णौ यस्य सः कर्णिलः इति भवति विवृद्धौ कर्णौ यस्य सः सः कर्णिलः तथा एवं स्वाङ्कवाचिनः इलजादयः प्रत्ययाः भवन्ति इति गणसूत्रम् किञ्चित् अधिकमिति विवृद्धौ कर्णौ कर्णः अस्य अस्ति इति कर्णिलः न कर्णः अस्य अस्ति इति कर्णिलः न तत्र आधिक्यं दर्शयति आधिक्यं दर्शयति विवृद्धौ कर्णौ यस्य सः कर्णिलः यदा गणेशः गणेशस्य कर्णौ गणेशस्य कर्णौ सामान्यापेक्षया बृहत् विशालमस्ति विशालः कर्णः तथा विशालौ कर्णौ तर्हि विवृद्धौ कर्णौ यस्य सः सः कर्णिलः इति रूपं भवति कर्णिलः तदेव वक्तव्यं तत्र विवृद्ध्यर्थे विवृद्ध्युपाधिकात् स्वाङ्कवाचिनः अङ्गवाचिनः शब्देभ्यः तत्र विवृद्धार्थे इलचादयः प्रत्ययः तर्हि कर्णशब्दाद् इलच् प्रत्ययः भवति यः यस्य यस्य बडे बडे कान्वाला इत्यर्थे विवृद्धौ कर्णौ यस्य सः कर्णशब्दः कर्णशब्दाद् इलच् कर्णशब्दाद् इलच् प्रत्ययः भवति कर्णशब्दाद् इलच् प्रत्ययः भवति चेत् किं भवति कर्णिल इति शब्दः भवति कर्ण इल कर्ण इल यस्य इति च इति अकारलोपः कर्ण इल कर्णिल इति सिद्धरूपं भवति इन् प्रत्ययः भवति चेत् कर्णी इति भवति इन् प्रत्ययान्तः कर्णिन् कर्णिन् इति नकारान्तशब्दः इन् कर्ण इन् कर्णिन् कर्णिन् इति भवति नकारान्तशब्दः कर्णीकर्णिनौ कर्णिनः इति सिद्धरूपं भवति कर्णिकः ठन् प्रत्ययः भवति चेत् कर्णिकः इति रूपं भवति कर्णिकः इति रूपं भवति तदनन्तरं पुनः मतुप् प्रत्ययः भवति चेत् कर्णवान् इति अर्थः भवति कर्णः अस्य अस्ति इति कर्णवान् इति न भवति जानातु वृद्धौ विवृद्धौ कर्णौ यस्य सः इत्यर्थे भवति एकगो पूर्वात् ठञ् नित्यम् इति अग्रिमं सूत्रम् एकगो पूर्वात् ठञ् नित्यम् इति त्रिपदं सूत्रम् एकगो पूर्वात् ठञ् नित्यम् इति त्रिपदं सूत्रम् सूत्रे तदस्य अस्ति अस्मिन् इति अनुवर्तते तदस्य अस्ति अस्मिन् इति अनुवर्तते तद्धिताः अज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति एते सर्वे यथापूर्वम् अधिकारसूत्राणि तत्र कः अर्थः भवति सूत्रार्थः कथं भवति इति पश्यामः एकशब्दपूर्वक तथा गोशब्दपूर्वकप्रातिपदिकेभ्यः एकश्च गौश्च एकगौ एकगावौ तौ पूर्वौ यस्य इति एकगोपूर्वः तस्माद् एकगोपूर्वात् इति विग्रहवाक्यं विग्रहवाक्यं पश्यतु कथं भवति विग्रहवाक्यम् एकश्च गौश्च एकश्च गौश्च एकगावौ तौ पूर्वौ यस्य इति एकगोपूर्वः तस्मात् एकगोपूर्वात् इति एकशब्दात् गोशब्दः पूर्वात् एकपूर्वात् गोपूर्वात् नित्यं ठञ् प्रत्ययः स्यात्
यद्यपि नित्यग्रहणाभावेपि ठञा इनिठनोः निवृत्तिः सिध्यति तथापि समुच्चयार्थक अन्यतरस्यां ग्रहणानुवृत्त्या मतुप् समुच्चीयते शतु सर्वत्र मतुप् भवत्यर्थम् तत्र तन्निवृत्त्यर्थं नित्यग्रहणम् इति मतुप् प्रत्ययः तु अत्र भवितुम् अर्हति स्म तर्हि आचार्यः किं वदति यद्यपि नित्यग्रहण अभावेपि सूत्रे नित्यग्रहण शब्दः दत्तः नित्यग्रहण शब्दस्य नित्यशब्दस्य ग्रहणं कर्तव्यं नास्ति यदि न क्रियते चेदपि चलति किमर्थं ठञ् प्रत्ययः विधीयते अनेन सूत्रेण ठञ् प्रत्ययः विधीयते चेत् स्वाभाविकं विधीयमानेन ठञ् प्रत्ययेन इनिठनोः निवृत्तिः तु सिध्यति एव अर्थात् यदि नवीनः प्रत्ययः विधीयते तर्हि स्वाभाविकं तत्र पूर्वतनप्रत्यय अनुवृत्तिप्रत्ययाणां पुनः आवश्यकता नास्ति तयोः निवृत्तिः तु भवत्येव तथापि किं भवति सर्वत्र समुच्चयार्थक अन्यतरस्यां ग्रहणं तु भवति तत्पूर्वमपि अहम् उक्तवान् अन्यतरस्याम् इति ग्रहणं सर्वत्र भवति अन्यतरस्याम् इति ग्रहणकारणेन तत्र मतुप् प्रत्ययः भवितुमर्हति तेन कारणेन नित्यम् इति योग्येन यदि योजनेन नित्यम् इति योजनेन तत् मतुप् प्रत्ययस्य निवृत्तिः भवति इति तन्निवृत्त्यर्थं नित्यग्रहणं तेन नित्यग्रहणस्य लाभः नाम मतुप् प्रत्ययः न स्यात् अत्र मतुप् प्रत्ययः न स्यात् इनिठनौ इति निवृत्त्यर्थम् एतस्य आवश्यकता नास्ति इनिठनौ इति निवृत्त्यर्थम् एतस्य आवश्यकता नास्ति किमर्थं नास्ति तस्य कारणं नाम नवीनप्रत्ययः तत्र ठञ् प्रत्ययः विधीयते तर्हि स्वाभाविकं तत्र इनिठनौ इति निवर्त्यते तर्हि पुनः नित्यशब्दस्य ग्रहणं किमर्थं तर्हि नित्यशब्दस्य ग्रहणम् अत्र अन्यतरस्यां ग्रहणं तु अस्ति एव अन्यतरस्यां ग्रहणेन तत्र मतुप् प्रत्ययः भवितुमर्हति तस्य मतुप् प्रत्ययस्य समुच्चयनं तत्र भवितुमर्हति तस्य निवृत्त्यर्थं सूत्रे किमुक्तं नित्यग्रहणम् इति तर्हि सूत्रार्थः स्पष्टः एकपूर्वात् गोपूर्वात् च नित्यं ठञ् प्रत्ययः स्यात् उदाहरणं ठञ् प्रत्ययः भवति यत् उदाहरणमस्ति ऐकशतिकः इति उदाहरणम् ऐकशतिकः इत्युक्ते एकशतम् अस्य अस्ति यदा कस्यापि हस्ते एकशतसुवर्णमुद्रा अस्ति अथवा एकशतं भूमि अस्ति एकर् किमपि यत्तमपि एकशतम् एकशतं तर्हि एकशतम् अस्य अस्ति एकशतम् अस्य अस्ति इत्यर्थे एकशतम् अस्य अस्ति इत्यर्थे तत्र एकशतशब्दात् तत्र ठञ् प्रत्ययः भवति ठञ् प्रत्ययः इति कृत्वा आदिवृद्धि ऐकशत ठकारस्य स्थाने ऐकादेशः ऐकशत ऐकशतिक एकशत इति भवति आदिवृद्धि भवति खलु ठञ् अस्ति ञित् अस्ति तद्विदेश चामादि आदिवृद्धि ऐकशत इक ऐकशतिक यस्यति चेत् अकारलोपः ऐकशतिक सुप्रत्ययवृत्ते विसर्ज्य ऐकशतिक एवमेवम् ऐकसहस्रिकः एकसहस्रम् अस्य अस्ति एकसहस्रम् अस्य अस्ति इत्यर्थे एकसहस्रम् अस्य अस्ति इति अर्थे ऐकसहस्रिकः इति शब्दः भवति अग्रिमः शब्दः गौशतिकः गोशतम् अस्य अस्ति गोशतम् अस्य अस्ति इत्यर्थे गोशतशब्दात् ठञ् प्रत्ययः आदिवृद्धि गौ भवति गौशत इक गौशतिक गौसहस्रिकः एवमेव गोसहस्रम् अस्य अस्ति इति गोसहस्रम् अग्रिमं सूत्रं
शतसहस्रान्तात् च निष्कात्, शतसहस्रान्तात् च निष्कात् इति अग्रिमं सूत्रम्। शतसहस्रान्तात् च निष्कात्, निष्क इति भवन्तः जानन्ति, निष्क इति एकः परिमाणवाचकः शब्दः, सुवर्णनिष्कम् इत्यादिकं वयं पठितवन्तः पूर्वं। निष्कशब्दः परिमाणवाचकः, निष्कात् परो इति असामर्थ्येपि सौत्रत्वसमास इति भावः। तत्र निष्कशब्दोत्तरवर्ती शत अनन्तरं सहस्र, एतेभ्यः प्रातिपदिकेभ्यः मत्वर्थे ठञ्प्रत्ययः स्यात् इत्यर्थः। निष्कात् परौ इत्यर्थे निष्कात् परौ, असामर्थ्येपि तत्र वस्तुतः शतसहस्रान् तत्र एवं नास्ति, अर्थात् निष्कशब्दः तदनन्तरं पुनः शतशब्दः सहस्रशब्दः, निष्कशत निष्कसहस्र। वस्तुतः असामर्थ्यमस्ति तत्र शब्दानां, निष्कात् परौ इति असामर्थ्यमस्ति। निष्कशतम् अथवा निष्कसहस्रम् इति वस्तुतः समासः योग्यः नास्ति, तथा सहस्रनिष्कम् इति करणीयं भवति, विपरीतं करणीयं भवति। वस्तुतः शतनिष्कम् अथवा सहस्रनिष्कम् इति भवति, निष्कसहस्रं निष्कशतम् इति तु भवितुं नार्हति, तथा सामर्थ्यं तत्र समासः भवितुं सामर्थ्यं नास्ति, परन्तु सौत्रत्वात् समासः, अर्थात् आचार्यः प्रयोगं कृतवान्, तेन कारणेन शतसहस्रान्तात् इति आचार्यस्य प्रयोगः, शतसहस्रान्तात् निष्कात् इति, अर्थात् निष्कशब्दः निष्कशब्दात् सह शतशब्दः अथवा निष्कशब्दात् सहस्रशब्दः यदि आगच्छति अन्ते इति आचार्यस्य निर्देशः अस्ति चेत् वयं किमर्थं न कुर्मः? तर्हि असामर्थ्येपि तत्र वस्तुतः सामर्थ्यं नास्ति, असामर्थ्येपि असामर्थ्येपि तत्र सौत्रत्वात् समासः, तत्र सौत्रत्वात् समासः सूत्रनिर्देशेन अत्र कारणेन समासः भवति, अन्यथा तत्र समासः भवितुं नार्हति, समासभवनकरणं योग्यं नास्ति, परन्तु आचार्यनिर्देशः अस्ति इति कृत्वा तत्र समासः अस्ति। तर्हि तत्र किमपि नास्ति, तथा अभवत्, अस्तु। तर्हि किं रूपमस्ति? निष्कात् परौ यौ शतसहस्रशब्दौ तदन्तात् प्रातिपदिकात् ठञ् स्यात् मत्वर्थे इति सूत्रार्थः, सूत्रार्थः स्पष्टः। निष्कात् परौ यौ शतसहस्रशब्दौ तदन्तात् प्रातिपदिकात् ठञ् स्यात्, ठञ् प्रत्ययः स्यात् कस्मिन् अर्थे? मत्वर्थे, मत्वर्थे भवति इति आशयः। नैष्कशतिकः, नैष्कसहस्रिकः इति रूपद्वयं, नैष्कशतिकः नैष्कसहस्रिकः इति रूपद्वयम्। निष्कशतम् अस्य अस्ति, निष्कशतम् अस्य अस्ति इत्यर्थे निष्कशतम् अस्य अस्ति इत्यर्थे निष्कशतशब्दाद् ठञ् प्रत्ययः आदिवृद्धि, नैष्कशत इक नैष्कशत इक नैष्कशतिक सुप्रत्ययवृद्धिविसर्गे नैष्कशतिकः, यस्य हस्ते निष्कशतम् अस्ति सुवर्णमुद्रा। एवमेवं निष्कसहस्रम् अस्य अस्ति इति नैष्कसहस्रिकः इति रूपं भवति, निष्कसहस्रम् अस्य अस्ति इत्यर्थे नैष्कसहस्रिकः इति शब्दः विस्तरः, एवं रूपद्वयं भवति। यप् प्रत्ययविधायकं सूत्रं, रूपात् आहत प्रशंसयोर् यप्, रूपात् आहत प्रशंसयोः
यप प्रत्यय विधायक सूत्र रूपात आहत प्रशंसयोः यप इति त्रिपदम सूत्र रूपात आहत प्रशंसयोः यप इति त्रिपदम सूत्रम तत्र तदस्य अस्ति अस्मिन् इति अनुवर्तते तदस्य अस्ति अस्मिन् इति अनुवर्तते तत्र एवम् अस्ति आहतम् तत्र सूत्रार्थः तु अस्ति आहते इति आहतम इति आहत विशेषणकात् प्रशंसा विशेषणकात् च रूपशब्दात् मत्वर्थे यप्पु प्रत्ययः स्यात् इत्यर्थः तत्र आहत विशेषणकात् यत्र आहतम इति शब्दः विशेषणरूपेण भवति अनन्तरं प्रशंसा विशेषणकात् यत्र प्रशंसा इति विशेषणं भवति तादृशरूपशब्दात् किं भवति यदा तत्र यप्पु प्रत्ययः भवति यदा प्रशंस्तं प्रशस्तं रूपम् अस्य अस्ति इति रूप्यः इति शब्दः भवति रूप्यो गौः अथवा आहतं रूपम् अस्य अस्ति इति रूप्यः कार्षापणः इत्यादि कार्षापणः इति नाणकविशेषः तर्हि एवम् एवम् एते सर्वे शब्दाः तत्र निष्पन्नाः भवन्ति रूप्यः आहतं रूपम् अस्य अस्ति इति रूप्यः कार्षापणः यदा रूप्यः कार्षापणः इत्युक्ते यदा उत्तम मोल्ड् मध्ये तद् सम्यक् मुद्रणं कृत्वा कृतं कार्षापणम् इत्यर्थः सुन्दरं कार्षापणम् इति रूप्यं रूप्यः तत् सम्यक् आहतं रूपम् अस्य आहतेन निष्पन्नं यदा आहतमिति यदा तत्र तत्र आह तत्र किं वदामः आघातादिकं कृत्वा यत् करोति निर्माणं करोति सुन्दरं कृतमस्ति तर्हि आहतं रूपम् अस्य अस्ति इति रूप्यः इति शब्दः रूप्यः कार्षापणः रूप्यः कार्षापणः इति शब्दः रूपशब्दात् आहतार्थे तत्र किं भवति रूपशब्दात् आहतार्थे यप् प्रत्ययः भवति रूप यप् पकारस्य इत्संज्ञालोप रूप य रूप्य रूप्य इति शब्दः भवति रूप्यः कार्षापणः प्रशस्तं रूपम् अस्य अस्ति इति रूप्यो गौः यदा बैल् गौः तस्य सुन्दरं रूपम् अस्ति प्रशस्तं रूपम् अस्य अस्ति इत्यर्थे रूपशब्दात् यत् प्रत्यये रूप्यः गौः यदा आहतम् इत्यर्थे एव अयं प्रयोगः भवति यत्र आहतार्थः नास्ति तत्र तु यप् प्रत्ययः न भवति रूपवान् इत्येव भवति तत्र रूपवान् इत्येव भवति तत्र यप् प्रत्ययः न भवति अन्येभ्योऽपि दृश्यते केवलम् एतयोः द्वयोः अर्थे रूपशब्दादेव इति तथा नास्ति अन्येभ्योऽपि दृश्यते इति वार्तिकमस्ति अन्यशब्देभ्यः अपि एवं यप्पु प्रत्ययः दृश्यते यदा हिम्याः पर्वताः गुण्याः ब्राह्मणाः एतादृशशब्दाः अपि सन्ति अर्थात् हिम्याः इत्युक्ते बहुलं हिमं येषु अस्ति तादृशपर्वतप्रदेशः हिमालयः तत्र यत्र हिमः बहु अस्ति हिमबहुलपर्वतं बहुलं हिमं येषु अस्ति इत्यर्थे येषु अस्ति इत्यर्थे हिमशब्दात् यप्पु प्रत्ययः तर्हि प्रथमा बहुवचने हिम्याः इति रूपं भवति हिम्याः पर्वताः तर्हि पश्यतु हिमशब्दादपि यप्पु प्रत्ययः अभवत् हिमशब्दादपि यप्पु प्रत्ययः भवति रूपशब्दादेव इति सूत्रे परन्तु अन्येभ्योऽपि दृश्यते कालखण्डस्य परिवर्तनेन अन्यशब्देभ्यः अपि सः प्रत्ययः आगतः स्यात् तर्हि तथा हिम्याः पर्वताः तथा अस्ति गुण्याः ब्राह्मणाः
इति द्वितीयः शब्दः गुणसंपन्नाः गुणाः येषु येषां वा सन्ति इति गुणाः येषु येषां वा सन्ति इत्यर्थे गुणशब्दात् यप् प्रत्ययः गुणशब्दात् यप् प्रत्ययः भवति चेत् गुण्य इति शब्दः भवति गुण य अकाररूपः गुण य गुण गुण्य गुण्याः इति रूपं भवति गुण्याः अस्माया मेधा स्रजो विनिः इति अग्रिमं सूत्रम् अस् माया मेधा स्रजः इति एकं पदम् अस् माया मेधा स्रजः इति एकं पदं विनि इति अपरं पदम् इति द्विपदं सूत्रम् एवं द्विपदं सूत्रम् अस् माया मेधा स्रजः इति द्विपदं विनिः इति द्विपदं सूत्रम् तत्र असित्यनेन असन्तं विवक्षितम् असन्तशब्दः तर्हि असन्त इत्यनेन असन्तं विवक्षितम् अस्प्रत्ययान्तशब्दः असन्त माया मेधा स्रज एभ्यः विनि प्रत्ययः स्याद् इत्यर्थः विनि इति प्रत्ययः विनि इति प्रत्ययः अस् इत्यनेन असन्तं विवक्षितम् असन्त माया मेधा स्रज एतेभ्यः विनि प्रत्ययः स्याद् इत्यर्थः प्रत्यये नकारादिकारः उच्चारणार्थः अर्थात् विनि इति प्रत्यये नकारोत्तर इकारः उच्चारणार्थः इकार नकारोत्तर इकारः उच्चारणार्थः तर्हि विन् इति अवशिष्यते विन् इति भवति यदा असन्तशब्दस्य उदाहरणमस्ति यशस् इति शब्दः यशस् इति शब्दः यशः अस्य अस्ति इति कृत्वा यशस्वी इति शब्दः यशः अस्य अस्ति कीर्तिः कीर्तिवाला कीर्तिः यशः अस्य अस्ति इति यशस् शब्दात् विन् प्रत्ययः तर्हि यशस्विन् इति शब्दः भवति सुप्रत्ययवृत्ते विसर्गे यश न तत्र प्रथमा एकवचने यशस्वी इति शब्दः भवति यशस्वी तत्र तसौ मत्वर्थे इति कारणेन तसौ मत्वर्थे इति सूत्रं वयं स्मरामः भसप्ज्ञा भवति भसप्ज्ञा भवति इति कृत्वा तस्मात् पुनः ऋत्व इत्यादिकं न भवति पक्षे मतुप् भवति वैकल्पिकं मतुप् मधुप् भवति चेत् यशस्वान् इति यशस्वान् इति मतुप् प्रत्ययान्तः यशस्वान् यशस्वान् इति रूपं भवति मतुप् मकारस्य वकारादेशः यशस्वान् इति रूपं मायाशब्दः मायाशब्दात् माया माया अस्य अस्ति इति माया अस्य अस्ति इति मायावी मायावी इति शब्दः माया अस्य अस्ति इति विन् मायाविन् इति शब्दः भवति मायाविन् इति नकारान्तशब्दः मायाविन् इति नकारान्तशब्दस्य विन् प्रत्ययान्तः शब्दः माया प्लस् विन् मायाविन् तर्हि सुप्र तत्र पुनः तत्र किं भवति मायावी इति रूपं भवति मायावी मायाविनौ मायाविनः व्रीह्यादिपाठात् इनिठनौ व्रीह्यादिगणे अयं शब्दः अस्ति मायाशब्दः व्रीह्यादिगणे अयं मायाशब्दः अस्ति तेन कारणेन किं भवति एते मायाशब्दादि इन् प्रत्ययः अपि भवितुमर्हति ठन् प्रत्ययः अपि भवितुमर्हति तर्हि एवम् इन् प्रत्ययः अनन्तरं ठन् प्रत्ययः द्वयं भवति चेत् इन् प्रत्ययः भवति चेत् मायि इति रूपं भवति मायि इति रूपं भवति अनन्तरं मायिकः इति रूपं भवति ठन् प्रत्ययः भवति चेत् मायिकः इति रूपं भवति
मेधा शब्दः भवति चेत् मेधावी इति रूपं भवति मेधा शब्दः मेधा शब्दात् बुद्धिमान् मेधास्य अस्ति इति मेधास्य अस्ति इति मेधावी मेधा शब्दः मेधास्य अस्ति इति मेधावी इति शब्दः मेधाविन् इति नकारान्त शब्दः मेधा प्लस विन् मेधाविन् सुप्र अनन्तरं पुनः प्रथमा एकवचने मेधावी इति रूपं मेधावी मेधाविनौ मेधाविनः इति सिद्धरूपं भवति क्विन्नन्दात् कुः इति अग्रिमं तत्र एकः नियमः क्विन् प्रत्ययस्य कुः इति कुत्वं भवति क्विन् प्रत्ययान्तशब्दस्य तत्र कुत्वं भवति तत्र स्रज इति शब्दः स्रक् स्रक् अस्य अस्ति इति माला स्रक् इति माला स्रक् अस्य अस्ति इति स्रक् अस्य अस्ति इति स्रज विन् चकारस्य स्थाने स्रज विन् भवति स्रज जकारस्य स्थाने कुत्वं भवति चेत् स्रग् इति भवति स्रज इति मूलशब्दः स्रक् स्रजौ स्रजः स्रज इति मूलशब्दः तस्मात् विन् प्रत्ययः जकारस्य स्थाने गकारः कुत्वं क्विन् क्विन् प्रत्ययस्य कुः इति कुत्वं भवति चेत् स्रग् भवति स्रग्विन् इति रूपं भवति स्रग्विन् तस्य प्रथमा एकवचने स्रग्वी इति रूपं भवति प्रथमा एकवचने स्रग्वी इति रूपं भवति इति तावदेव अस्ति अस्तु